ॐ श्री महागणपतये नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। महानारायणोपनिषत्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अम्बस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंषि समनुप्रविष्ट प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुं सञ्च विचैति सर्वै यस्मिन् देवा अधिविश्वे निषेधुः तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन् येनावृतं कञ्च दिवं महीञ्च येनादित्यस्तपति तेजसा राजसा च यमन्तसमुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यद प्रसूता जगद प्रसूतितो येन जीवान्यजसर्ज भूम्याम् यदोषधीभिः पुरुषान् पशुभिश्च विवेश भूतानि चराचराणि अधः परन्नान्यदनीयसगुं हि परात् परयन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणन्तमसः परस्तात् तदेवर्तन्तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापस प्रजापतिः सर्वे निमेषा जग्निरे विद्युतः पुरुषादधि कला मुहूर्ता काष्ठा अर्चाहोरात्रा च सर्वशः अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् स आप प्रदुगे उभे इमे अन्तरिक्षमतो सुवः नैनमूर्ध्वन्न नित्यं च न मध्ये परिजग्रवत् न तस्येष कश्चन तस्य नाम महत्यशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चैनम् कृता मनीषा मनसा विक्लृप्तो येनं विदुरमृतास्ते भवन्ति अद्य सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवप्रदिशो नु सर्वा पूर्वो हि जातः स उगर्भे अन्तः स विजायमानः स जनिष्यमानः प्रत्यङ्मुख आस्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् सम्भागोभ्यां नमति सम्पदत्रैर्या वा पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन्निदगुं सञ्च विचैकगुं स ओदप्रोदश्च विभुः प्रजासु प्रदत्वोचे अमृतन्नो विद्वान् गन्धर्वो नाम निहितं गुहासु
त्रीणि पदानि हिता गुहासु यस्तद्विद्व सवितुः स नो बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानासृति ये धामान्यभ्यैरयन्त परित्या वा पृथिवी यन्ति सद्य परिलोकान् परिदिश परिसुवः ऋतस्य सन्तुं विततं विसृत्य तदपश्य तद्भवत्प्रजासु परित्य लोकान् परित्य भूतानि परित्य सर्वा अप्रदिशो दिशश्च प्रजापति प्रथमजा ऋतस्यात्मना मानमभिसम्बभूव सदसत्पदिमद्भुतं प्रियमिन्द्रस्य काम्यम् मेधामयाशिषम् उद्दीप्य स्वजातवेदोपग्नन्निर्वृतिं मम पशुगश्च मह्यमावह जीवनं च दिशो दिश मानो हि गुंसि जातवेदो कामश्वं पुरुषं जगत् अभिव्रदग्न आगहि श्रिया मा परिपातय पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदगुस्राय धीमहि तन्नो नारसिंह प्रचोदयात् भास्कराय विद्महे महद्युदिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालिलाय धीमहि तन्नो अग्नि प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं करतु मे पापं दूर्वा दुःस्वप्ननाशनी काण्टात् प्ररोहन्ति परुष परि एवानो दूर्वे प्रतनो सहस्रेण शतेन च या शतेन प्रतनोषि सहस्रेण विरोहसि तस्या आस्ते देवीष्टके विधेम हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे भूमिर्धेनुर्धरणि लोकधारिणि उद्धृतासि वराहेन कृष्णेन शतबाहुना मृत्तिके हन मे पापयन्मया दुष्कृतं कृतम् मृत्तिके ब्रह्म दत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम् मृत्तिके प्रतिष्ठिते सर्वं तन्मे निर्नुत मृत्तिके तया हतेन पापेन गच्छामि परमां गतिम् यत इन्द्रभयामहे ततो नो अभयं कृति मघवच्चग्दि तव तन्न ऊतये विद्विषो विमृधो जहि स्वस्तिधा वितस्पतिर्वृत्रका विमृधो वशि
वृषेन्द्रः पुरयेतु न स्वस्तिता अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु आपान्तमन्योस्त्रिपलप्रभर्माद्रुनिश्चिमी वाचरुमागुं ऋजीषीम् सोमो विश्वा आन्यत सावनानि नार्वागिन्द्रं प्रतिमानानि देवुः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमदसुरुचो वेन आवह स बुध्निया उपमा अस्य विष्टा सदश्च योनिमसदश्च विवह श्योना पृथिवी भवान् ऋक्षरा निवेशनि यच्चा न शर्म सप्रता आह गन्धद्वारां तुरादशा नित्यपुष्टाङ्करीषिणीम् ईश्वरिगुं सर्वभूतानां तामिकोपक्वहे श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखा वै देवा चन्दोभिरिमा लोकाननपजय्यमभ्यजयन् महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेषी सोमानगुस्वरणं कृणुहि ब्रह्मणस्पते कक्षिवन्तय्य औषिजम् शरीरयज्ञशमलं कुसीदं तस्मिन् सीदतु योऽस्मान् द्वेष्टि शरणं पवित्रं विदतं पुराणं येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूता अधिपाप्मानमरातितरेम सजोषा इन्द्र सगनो मरुद्भिः सोमं बिभवृत्रहञ्चूर विद्वान् जघिशत्रुगुं प्रभमृधो नुध स्वाता भयं कृणुहि विश्वतो नः सुमित्राण आपवोषधय सन्तु धुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मः आपोहिष्टमयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते कणः उषतिरिव मातरः तस्मा अरङ्गमामवो यस्यक्षाय जिन्वत आपो जनयता च नः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽद्यः यदपाक्रूरै यदमेद्यै यद शान्तं तदपगच्छतात् अद्याशनादतिपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आह्यवमर्शतु सोगमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नाकस्य पृष्ठमारुह्य गच्छेत् ब्रह्म स लोकताम् यच्चाप्सु वरुणः स पुनात्वमगर्षणः इमे मे गङ्गे यमुने सरस्वती सुदित्रे सोमगुं सुचता पारुष्णिया असिग्निया मरुद्रुद्रे वितस्तया जीकीये शृणोह्या शुशोमया ऋतं च सत्यं चाभिजातपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अघोरात्राणि विदधद्विश्वस्य मेषदो वशीम्
सूर्यचन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमतो सुवः यपृथिव्यागुं रजस्वमान्तरिक्षे विरोधसि इमागस्तदपो वरुण पुनात्वमगशनः पुनन्तु वसव पुनातु वरुण पुनात्वमगशनः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृता लोकानेष मृत्योर्हिरण्मयम् द्यावा पृथिव्योर्हिरण्मयगसग्श्रितगुं सुवः सनः सुवसगुं शिशादि आद्रिज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योगमस्मि ब्रह्माहमस्मि अगमस्मि ब्रह्माहमस्मि अगमेवाहं जुहोमि स्वाहा अकार्यकार्यवकीर्णिस्तेनो भ्रूणकाजुरुतल्पगः वरुणो पापमगशनस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुं रोदयस्व प्रवदन्ति धीराः आक्रान् समुद्र प्रथमे विधर्मं जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत्सोमो वावृते सुवान इन्दुः जातवेदसे सुनमाम सोममराति यतो निदहाति वेदः सनपश्यदधि दुर्गाणि विश्वानावेव सिन्धुन्दुरिदाद्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टान् दुर्गां देवीकुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पादयानव्यो अस्मान् स्वस्ति विरदि दुर्गाणि विश्वा पूच पृथ्वी बहुलान पूर्वी भवतो कायतनयाय शय्योः विश्वानिनो दुर्गः जातवेदसिन्धुन्ननावातुरिदाति पश्यि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविदा तनुनाम् प्रदनाजितकुं सखमानमुग्रमग्निकुं कुहेम परमा सदस्तात् सनपश्यदधि दुर्गाणि विश्वाश्रमदेवो अधिदुरिदात्यग्निः प्रत्नोषि कमीज्यो अध्वरेषु सनाचहोतानव्यक्ससत्सि स्वाञ्च आग्ने तनुवं विप्रय स्वास्मव्यञ्च सौभगमाय जश्व गोपेजुष्टमयि जोनिषिक्तन्तवेन्द्रविष्णुरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णविल्लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् भूरन्नमग्नये पृथिव्यै स्वाहा भुवोन्नं वायवेन्तरिक्षाय स्वाहा सुवरन्नमादित्याय दिवे स्वाहा भूर्भुवः सुवरन्न चन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरन्नमो भूरग्नये पृथिव्यै स्वाहा भुवो वायवेन्तरिक्षाय स्वाहा सुवरादित्याय दिवे स्वाहा भूर्भुवः सुवचन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरन्न ओम् भूरग्नये च पृथिव्यै च महते च स्वाहा भुवो वायवे चान्तरिक्षाय च महते च स्वाहा सुवरादित्याय च दिवे च महते च स्वाहा भूर्भुवः सुवचन्द्रमसे च नक्षत्रेभ्यश्च दिग्भ्यश्च महते च स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवर्मकरो पाहिनो अग्नयेन से स्वाहा पाहिनो विश्ववेदसे स्वाहा यज्ञं पाहि विभावसो स्वाहा सर्वं पाहि शतक्रतो स्वाहा पाहिनो अग्न एकया पाह्यत द्वितीयया पाह्योजन् तृतीयया पाहि गीर्भिश्च तत्सृभिर्वसो स्वाहा
यच्छन्दसा वृषभो विश्वरूपच्छन्दोऽभ्यच्छन्ता गुंस्याविवेश स चागुंशिक्यः पुरोवाचोपनिषद्दिन्द्रे ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवस्सुवच्छन्त नमो ब्रह्मणे धारणं मे अश्वनिकरणं धारयिता भूयासं कर्णयो श्रुतं मायोद्व ममामुष्य ॐ ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपोधमस्तपः शमस्तपो दानं तपो यज्ञं तपो भूर्भुवस्सु ब्रह्म तदुपास्यैतत्तपः यथा वृक्षस्य सम्पुष्पितस्य दूरात् गन्तो वात्येवं पुण्यस्य कर्मणो दूरात् गन्तो वाति यथा सिद्धारां कथते वहितामवक्रामे यद्युगे युगे हवा विह्वयिष्यामि कर्तं पदिष्यामीत्येव ममृतादात्मानं जुगुप्स्येत् अनोरणीयान्मकतो महीयान्नात्मा गुहायां निहितोऽस्य जन्तोः नमः क्रतुं पश्यति भीतशोको धातु प्रसादान्महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्ताचिषः समिदः सप्त जिह्वाः सप्त इमे लोका येषु चरन्ति प्राणा गृहाशयान्निहिता सप्त सप्त अथ समुद्रा गिरयश्च सर्वेऽस्माद्यन्तन्ते सिन्धवः सर्वरूपाः अथ च विश्व ओषधयो रसाच्च येनैष भूततिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां ऋषिविप्राणां महिषो मृगाणां श्येनो गृध्राणागो स्वदितिर्वणानागुं सोमः पवित्रमध्ये तिरे भन् अजामे कालोहितः शुक्लकृष्णां बह्वीं प्रजां जनयन्ति गुंसरूपाम् अजो एको दुषमानो नुषेते जगत्येनां मुक्तभोगामजो ओन्यः अगुंसशुचिषद्वसुरन्तरिक्षद्दोता वेदिषदधिपिर्धुरो नसत् दृषद्वरसत् दसाद्यो मसदब्जा गोजा ऋतज अद्रिज ऋतं बृहत् घृतमिमिक्षिरे घृतमस्य योनिर्घृते श्रिता घृतमुवस्य धाम अनुष्वदमावह मादयस्व स्वाहा कृतं वृषभवक्षि हव्यम् समुद्रा दुर्भिर्मधुमागुम् उदारतु भागुं सुनासमृतत्वमानट् घृतस्य नाम गुह्यं यदस्ति जिह्वा देवानाममृतस्य नाभिः वयं नाम बभ्रवाम घृते नास्मिन् यज्ञे धारयाम नमोभिः उपब्रह्मा शृण्वन् शस्यमानं चतुशृङ्गो वमिद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धा वृषभो रोरव इति महो देवो मत्यागुम् आविवेश त्रिदाकितं पणिभिर्गुह्यमानं कविदेवासो घृतमन्वविन्दन् इन्द्र एकगुं सूर्य एकं जजान वेनाते गगुस्वदयानिष्टचक्षुः यो देवानां प्रथमं पुरस्ताद् विश्वादियो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानगुं सनो देवः शुभया स्मृत्या संयुनक्त् यस्मात् परं नाम किञ्चिदमन्नानि यो नज्यो योऽन्ति कच्चित् वृक्ष इव स्तब्धो दिवि तिष्ठत्येकस्ते नेदं पूर्णं पुरुषेण सर्वम् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः
परेण नाकं निहितं गुहायां विभ्राजतेत्यद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चिताता सन्न्यासयोगाद्यतय शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दग्रं विपापं परमेष्म भूतयत्पुण्डरीकं पुरमद्य सद्गस्तम् तत्रापि दग्रं गगनं विशोकस्तस्मिन् यदन्तस्तुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहस्रशीर्षं देव विश्वाक्षौ विश्वशम्भुवम् विश्वनारायणं देवमक्षरं परमं पदम् विश्वतः परमानित्यं विश्वनारायणगुं हरिम् विश्वमेवेदं पुरुषत्वद्विश्वमुपजीवति पते विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणमगाज्ञेयं विश्वात्मानं परायणम् नारायण परो ज्योतिरात्मा नारायण परः नारायण परब्रह्म तत्त्व नारायण परः नारायण परो ध्यात्या ध्यान नारायण परः यच किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिः च सर्वव्याप्य नारायण स्थितः अनन्तमव्ययं कविं समुद्रेन्दं विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयच्चाप्यधोमुखम् अतो निश्चापितस्यान्ते ज्ञाप्यमुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्दतगुं शिलाभिस्थूलं पत्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानद्भिर्विश्वाचिर्विश्वतो मुखः सोऽग्रभुग्विभजन्तिश्चन्नाकारमज्जर कविः तिर्यगोद्वमदशागिरश्मयस्तस्य सन्तता सन्तापयति स्वं देवमापदतलमस्तकः तस्य मध्ये वनिशिका अन्योद्वा व्यवस्थितः नीलतो यतमध्यस्तद्विद्युल्लेखे भास्वरा नीवारशुकवत्तन्वी पीता वा आस्मत्यनोपमा तस्य आशिकाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिश्चेन्द्र सोऽक्षर परमस्वराट् आदित्यो वा एष एतन्मण्डलं तपति तत्र ऋचस्तदृचा मण्डलगुंस ऋचाल्लोकोत्तय एष एतस्मिन् मण्डले दीप्यते तानि सामानि साम्नां लोकोत्तय एष एतस्मिन् मण्डले शिशि पुरुषस्तानि यजुगुंसि स यजुषा मण्डलगुंस यजुषां लोकस्यैषा त्रय्येव विद्यातपतीय येषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो वै तेज ओजो बलयशश्चक्षुश्रोत्रमात्मा मनो मन्योर्मनुर्मृत्यो सप्त्यो मित्रो वायुराकाश प्राणो लोकपालकः तत्सत्यन्नमृतो जीवो विश्वकथमस्वयंभू ब्रह्मैतमृत एष पुरुष एष भूतानामधिपति ब्रह्मणः सायुज्यगुं स लोकतामाप्नोत्येतासामेव देवतानागुं सायुज्यगुं षष्टिष्ठागुं समाल लोकतामाप्नोति य एवं वेदेभ्योपनिषत् निधनपदये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः
परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रम् पवित्रम् सत्यो जातम् प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कालविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यभागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्ष विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्तन्मको नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोकेश रुद्रस्तस्मै रुद्राय नमो अस्तु कद्रुद्राय प्रचेतसे मेदुष्टमाय तव्यसे वोचेम शन्तमगुं कृते सर्वोकेश रुद्रस्तस्मै रुद्राय नमो अस्तु यस्य वै कङ्कत्यग्निहोत्र हवनि भवति प्रत्येवास्याहुधव्यस्तिष्ठन्त्यतो प्रतिष्ठित्यै कृणुष्व पाञ्च इति पञ्च अदितिर्देवा गन्धर्वा मनुष्या पितरो सुरास्तेषागुं सर्वभूतानां माता मेदिनी मकता महीसा भित्री गायत्री जगद्युर्वी पृथ्वी बहुला विश्वा भूता कतमा कायासा सत्येत्यमृते तु वसिष्ठः आपो वा इदगुं सर्वं विश्वभूतान्याप प्राणा वा आप पशव आपो नमापो मृतमाप सम्राडापो विराडाप स्वराडाप छन्दागुस्यापो ज्योतिगुस्यापो यजुगुस्याप सत्यमाप सर्वा देवता आपो भूर्भुवः सुवरापरो आप पुनन्तु पृथिवीं पृथिवी भूता पुनन्तु मां पुनन्तु ब्रह्मणस्पति ब्रह्मभूता पुनन्तु मां यदुच्छिष्टमभोज्यं यद्वा तुश्चरितं मम सर्वं पुनन्तु मामापो सतां च प्रतिगृह्य स्वाहा अग्निश्च मामन्युश्च मन्युपदयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यदग्ना पापमकाशम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा अगस्तदुपतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सत्ये ज्योतिषि जुहोमि स्वाहा सूर्यच्च मामन्युच्च मन्युतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्र्या पापमकाशम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा रात्रिस्तदवलुम्पतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्म इत्याशम् गायत्रं चन्तं परमात्मं स्वरूपं सायुज्यं विनियोगम् आयातु वरदा देवी अक्षरं ब्रह्म संहितं गायत्री छन्दसामादेदं ब्रह्म जुषुष्व मे यदग्नात् कुरुते पापं तदग्नात् प्रतिमुच्यते
यद्रात्रियात् कुरुते पापं तत्रात्रियात् प्रदिमुच्यते सर्ववर्णे महादेवी सन्ध्या विद्ये सरस्वती ओजोऽसि सवोऽसि बलमसि प्राजोऽसि देवानाब्दामनामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरो गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दश्रीमावाहयामि श्रियमावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्र ऋषिः सविता देवताग्निर्मुखं ब्रह्मा शिरो विष्णोर्हृदयगुं रुद्रशिखा पृथिवी योनि प्राणापानौ व्यानो दानः समाना सप्राणा श्वेतवर्णा साङ्ख्यायनः सगोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपदा षट्कुक्षि पञ्चशीर्षोपनयते विनियोग ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरम् उत्तमे शिखरे जाते भूम्यां पर्वतमूर्धिनि ब्राह्मणेभ्योऽभ्यनो ज्ञाता गच्छ देवी यथा सुखम् स्तुतो मया वरदा वेदमाता प्रचोदयन्ति पवने द्विजाता आयुपृथिव्यां द्रविणं ब्रह्म वक्षसं मह्यं दत्त्वा प्रजातुं ब्रह्म लोकम् गृणे सूर्य आदित्यो न प्रभावाद्यक्षरम् मधुक्षरन्ति तद्रसम् सत्यं वै तद्रसमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरो ब्रह्ममेतु मां मधुमेतु मां ब्रह्ममेव मधुमेतु मां याते सोम प्रजावत्सोऽभिसो अहम् दुष्वप्नकन्दृष्णक शकम् याते सोम प्राणागुस्ताञ्जुहोमि त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणा त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देव सवित प्रजावत्सामि सौभगम् परादुष्वप्नियगुं सुव विश्वानि देव सवित दुरितानि परासुव यद्भद्रं तन्म आसुव मधुवाताऋतायते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्द्वोषधीः मधुनक्तभुतोषसि मधुमत्यातिभगुं प्रजग मधुद्यौरस्तु न पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः य इमं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणा त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मा देवानां पदवी कविना मृषेत् विप्राणां महिषो मृगाणाम् श्येनागृद्राणागुस्वदितिर्वणानागुं सोमः पवित्रमत्येतिरे भन् आगुंशसुचेषद्वसुरन्तरिक्षदाता वेदिषदधितुरो नसत् वृषद्वरसदृदसा हेमसा तप्चा भोजा ऋतजा अद्रिजा ऋतं बृहत् ऋचेत्वा रुचेत्वा समिश्रवन्ति सरितो नदेनाः अन्तर्कृता मनसा भूयमानाः घृतस्य धारा अभिचाकषीमि
हिरण्ययो वेदसो मध्य आसाम् तस्मिन् सुपर्णो मधुकृत्कुलायि भजनास्ता मधुदेवताभ्यः तस्या सते करय सप्ततीरे स्वदां दुगान अमृतस्य धाराम् य इदं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् वीरहत्या वा एते घ्नन्ति ये ब्राह्मणा त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ मेधा देवी जुषमाना आगाद्विश्वाते भद्रासु मनस्यमाना नुदमाना दुरुक्ता बृहत्वदेम विदते सुवीरा आह त्वया जुष्ट ऋषिर्भवति देवी त्वया ब्रह्मा गतश्रीरुदत्वया त्वया जुष्ट चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेदे मेधाम इन्द्रो ददातु मेधां देवी सरस्वती मेधा मे अश्विना उभावा दत्तां पुष्करस्रजा अप्सरासु चय मेधा गन्धर्वेषु चयन्मनः दैवी मेधा सरस्वती सामा आमेधा सुरभिर्जुषदाम् आमा आमेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीजगम्या ऊर्जस्वती पयसा पिन्वमाना सामा आमेधा सुप्रतीका जुषन्दाम् मयि मेधा मयि प्रजा मय्यग्निस्तेजो ददातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं ददातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो ददातु अपैतो मृत्यु नमृतन्न आगन्वैवस्वतो नो अभयं कृणोत् पर्णं वनस्पतेरिवा विनशीयतागुं रयि सचता न शचीपतिः परं मृत्यो अणुपरेहि पन्तां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमि मानप्रजागुं रीरिषो मोत वीरान् वातं प्राणं मनसान्वारभामहे प्रजापति यो भुवनस्य गोपाः स नो मृत्यो श्रायतां पात्वगुंहसो जोग्जीवा जरामशीमहि अमृत्र भूया यत्यमस्य बृहस्पते हविषस्तेरमुञ्चः प्रत्यौहतामश्विना मृत्युमस्माद्देवानामग्ने भेषजा शचीभिः हरिगुं हरन्तमनुयन्ति देवा विश्वस्येषानं वृषभं मतीनाम् ब्रह्मस्वरूपमनुमेतमागादयनं मा विभधिर्विक्रमस्व शल्कैरग्निपिन्धान उभौ लोकौ सनमहम् उभयो लोकयोर्द्वासि मृत्युं तराम्यहम् माचिदो मृत्यो मा बधिर्मा मे बलं विवृहा मा मोषीः प्रजा मामेरीरिष आयुरग्रचक्षसं त्वा हविषा विदेम मानो महान्तमुदमानो अर्भकं मान उक्षन्तमुदमान उक्षितम् मानो वदे पितरमोद मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानसो केतनय मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रावामितो बधिर्हविष्मन्तो नमसा विधेमते प्रजापते न त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामासे जुहुस्तन्नो अस्तु वयगुस्याम पतयोरयीनाम् स्वस्तिदा विषस्पतिर्वृत्रका विमृदो वशी वृषेन्द्र पुर एतु न स्वस्तिदा अभयङ्करः त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं पाशा मृत्यो मत्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा देवकृतस्यैनसो वयजनमसि स्वाहा मनुष्यकृतस्यैनसो वयजनमसि स्वाहा पितृकृतस्यैनसो वयजनमसि स्वाहा
आत्मकृतस्यैनसो वयजनमसि स्वाहा अन्यकृतस्यैनसो वयजनमसि स्वाहा अस्मात्कृतस्यैनसो वयजनमसि स्वाहा यद्दिवा च नक्तं चैन चकृम तस्य वयजनमसि स्वाहा यस्वपन्तश्च जाग्रतश्चैन चकृम तस्य वयजनमसि स्वाहा यस्सुषुप्तश्च जाग्रतश्चैन चकृम तस्य वयजनमसि स्वाहा यद्विद्वागुंसच्चाविद्वागुंसश्चैनश्चकृम तस्य वयजनमसि स्वाहा येन सो वयजनमसि स्वाहा यद्वो देवाच्चकृम जिह्वया गुरुमनसो वा प्रयुति देवहेडनम् अरावायानो अभितुच्छो नायते तस्मिन् तदेनो वसवो निदेतन स्वाहा कामोकाशीन् नमः कामोकाशीत् कामः करोति नागं करोमि कामः कर्ता नागं कर्ता कामः कारहिता नागं कारहिता एष ते कामकामाय स्वाहा मन्युरकाशीन् नमो नमः मन्युरकाशीन् मन्युः करोति नागं करोमि मन्युः कर्ता नागं कर्ता मन्युः कारहिता नागं कारहिता एष ते मन्यो मन्यवे स्वाहा तिलाञ्जुहोमि सरसागुं सपिष्टान् गन्धारमम वित्ते रमयन्तु स्वाहा गावो हिरण्यं धनमन्नमानगुं सर्वेषागुश्रियै स्वाहा श्रियं च लक्ष्मीं च पुष्टिं च कीर्तिं चान्विन्यताम् ब्रह्मण्यं बहुपुत्रताम् श्रद्धा मेदे प्रजा सन्ददातु स्वाहा तिला कृष्णा तिला श्वेता तिला सौम्या वशानुगाः तिला पुनन्तु मे पापं यत्किञ्चित् दुरितं मयि स्वाहा चोरस्यान्नं नवश्राद्धं ब्रह्मः गुरुतल्पगः गोस्तेयगुं सुरा पापन् भ्रूणहत्या तिला शान्तिगुं शमयन्तु स्वाहा श्री च लक्ष्मी च पुष्टि च कीर्तिं च नृण्यताम् ब्रह्मण्यं बहुपुत्रताम् श्रद्धा मेधे प्रज्ञातु जातवेदः सन्ददातु स्वाहा प्राणापानव्यानो दानसमानामेषु स्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा वाङ्मनश्चक्षुश्रोत्र जिह्वाग्रानरेतो भक्त्यकृति सङ्कल्पमेषोद्यन्ता ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा त्वच्चर्ममागुंसरुधिरमेधो मज्जा स्नायवोऽतीनिमेषोष्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा शिरपाणिपादपार्श्वपृष्ठेरुधर जङ्गशिष्णोपस्तपायवो मे शोष्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा उत्तिष्ठ पुरुष हरित पिङ्गल लोकिताक्षि देहि देहि ततापयिता मे शोष्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा पृथिव्याः पतेजो वायुराकाशो मे शोध्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा शब्दस्पर्शरूपरसगन्धा मे शोध्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा मनोवाकाय कर्माणि मे शोध्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा अव्यक्ताभावैरहङ्कारै ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा आत्मा मे शोध्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा अन्तरात्मा मे शोध्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा परमात्मा मे शोध्यन्तां ज्योतिरगं विरजा विपाप्मा भूयास स्वाहा
क्षुते स्वाहा क्षुद्विपासाय स्वाहा विविद्यै स्वाहा ऋग्विदानाय स्वाहा अशोईकाय स्वाहा क्षुद्विपासामलं ज्येष्ठामललक्ष्मीर्नाश्रयाम्यहम् अभूतिमसमृद्धिम् च सर्वार्निर्नुत्तमे पाप्मानगो स्वाहा अन्नमय प्राणमय मनोमय विज्ञानमयमानन्दमयमात्मा मे शोध्यन्ताम् ज्योतिरगविरजाम् विपाप्मा भूयास गो स्वाहा अग्नये स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा ध्रुवाय भूमाय स्वाहा ध्रुवक्षितये स्वाहा अच्युतक्षितये स्वाहा अग्नये द्विष्टकृते स्वाहा धर्माय स्वाहा अधर्माय स्वाहा अद्य स्वाहा ओषधि वनस्पतिभ्यः स्वाहा रक्षो देवजनेभ्यः स्वाहा गृहाभ्यः स्वाहा अवसानेभ्यः स्वाहा अवसानपदिभ्यः स्वाहा सर्वभूतेभ्यः स्वाहा कामाय स्वाहा अन्तरिक्षाय स्वाहा यदेचति जगति यच्चेष्टति नाम्नो भागोऽयं नाम्ने स्वाहा पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्यः स्वाहा इन्द्राय स्वाहा बृहस्पतये स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा स्वदा पितृभ्यः स्वाहा नमो रुद्राय पशुपतये स्वाहा देवेभ्यः स्वाहा पितृभ्यः स्वदासु भूतेभ्यो नमः मनुष्येभ्यो हन्ता प्रजापतये स्वाहा परमेष्ठिने स्वाहा यथा कूपशतधार सहस्रधारो अक्षितः एवामे अस्तु धान्यगुं सहस्रधारमक्षितम् धनधान्ये स्वाहा ये भूता प्रचरन्ति दिवा नक्तम् बलिमिच्छन्तो विदतु तस्य प्रेष्याः तेभ्यो बलिम् पुष्टिकामो हरामि मयि पुष्टिम् पुष्टिमतिर्ददातु स्वाहा ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु स्वं यज्ञस्वं वषट्कारस्वमिन्द्रस्वं रुद्रस्वं विष्णुस्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं भूर्भुवः सुवरो श्रद्धायां प्राणे निविष्टो मृतं जुहोमि श्रद्धायां निविष्टो मृतं जुहोमि श्रद्धायां व्याने निविष्टो मृतं जुहोमि श्रद्धायामुदाने निविष्टो मृतं जुहोमि श्रद्धायागुं समाने निविष्टो मृतं जुहोमि ब्रह्मणिम आत्मामृतत्वाय अमृतोपस्तर नमसि श्रद्धायां प्राणे निविष्टो मृतं जुहोमि शिवो मा शिषप्रदाहाय प्राणाय स्वाहा श्रद्धायापमाने निविष्टो मृतं जुहोमि शिवो मा दिशाप्रदाहाय अपानाय स्वाहा श्रद्धायां व्याने निविष्टो मृतं जुहोमि शिवो मा शिवप्रदाहाय व्यानाय स्वाहा श्रद्धायामुदाने निविष्टो मृतं जुहोमि शिवो मा शिवप्रदाहाय उदानाय स्वाहा श्रद्धायागुं समाने निविष्टो मृतं जुहोमि शिवो मा विशाप्रदाहाय समानाय स्वाहा ब्रह्मणिम आत्मामृतत्वाय अमृताभिधानमसि श्रद्धायां प्राणे निविश्यामृतगुं हुतम् प्राणमन्नेनाप्यायस्व
श्रद्धायामपाने निवेश्यामृतगुम्फुतम् अपानमन्नेनाप्यायस्व श्रद्धायाव्याने निवेश्यामृतगुम्फुतम् व्यानमन्नेनाप्यायस्व श्रद्धायामुदाने निवेश्यामृतगुम्फुतम् उदानमन्नेनाप्यायस्व श्रद्धायागुं समाने निवेश्यामृतगुम्फुतम् समानन्मन्नेनाप्यायस्व अङ्गुष्टमात्रः पुरुषोऽङ्गुष्टम् च समाश्रितः ईश सर्वस्य जगतः प्रभुः प्रीणाति विश्वभुक् वाङ्म आसन् नसो प्राणः अद्यो चक्षुः कर्णयो श्रोत्रम् बाहुवोर्बलम् ऊरुवोरोजः अरिष्टो विश्वान्यङ्गानि तनुः तनुवा मे सह नमस्ते अस्तु मामाहिगुंसीः वयम् सुपर्णा उपते दुरीन्द्रम् प्रियमेधा ऋषयो नादमानाः अवत्वान्तमो ऊर्मुखी मूर्धे चक्षुर्मुमुग्ध्यस्मान्निदयेव बद्धान् प्राणानाम् क्रन्तिरुद्रो मामिशान्तकः तेनानेनाप्यायस्व नमो रुद्राय विष्णवे मृत्योर्मे पाहि त्वमग्ने द्युभिस्वमाशु शुशुनि शुष्य